Start today's Maitri Milan session with 3 rounds of Omkara. Inhale. Starting prayer. Om Sahana Bhavatu Sahana Bhunaktu Sahaviryam Karavavahai Tejasvinavadhitamastu ma vidvishavahai. Om Shanti Shanti Shanti. योग गणपति मूल मंत्र. ओम हम संगम भगवते नित्य योग युक्ताय सच्चिदानंद रूपिणे विनायकाय नमः. श्री दक्षिणामूर्ति प्रार्थना. ईश्वरो गुरुरात्मेति मूर्ति भेद विभागिने व्योमवद्व्याप्त देहाय दक्षिणामूर्तये नमः. स्वामी विवेकानंद प्रार्थना. नमः श्री यतिराजाय विवेकानंद सूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे. सामरस्य प्रेयर फॉर हार्मनी फ्रॉम ऋग्वेद. ओम संगच्छध्वं संवदध्वं संभो मनांसि जानतां देवा भागै यथा पूर्वे संजानाना उपासते समानो मंत्रः समितिः समानी समानं मनस्सह चित्तमेषां समानं मन्त्रमभिमन्त्रयेवः समानेन वो हविषा जुहोमि समानी आकुतिः समाना हृदयानि वः समानमस्तु वो मनः यथा वस्तु सहासति. पंचांगम. अद्यतन पंचांगम सप्तविंशत्यधिक एकशतोत्तर पंचसहस्रतम कलियुगाब्दः श्री विश्वावसु नाम संवत्सरः उत्तरायणं वसंत ऋतुः वैशाख मासः कृष्णपक्षः अमावस्या तिथिः कृत्तिका नक्षत्रं सुकर्म योगः नागवकरणं भौमवासरः. Today's date 27th May 2025 Tuesday. तिथेश्च श्रियमाप्नोति वारादायुष्यवर्धनं नक्षत्राधरते पापं योगात् रोगनिवारणं करणात् कार्यसिद्धिश्च पंचांगफलमुत्तमं. सर्वेषां शुभमस्तु. Okay, let's do Bhakti Yoga Shloka Sangraha. Bhakti Yoga Shloka Sangraha Dhyana Shloka. All together.
वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। अथ श्रीमद्भगवद्गीतासु भक्तियोगश्लोकसङ्ग्रहः। श्रीभगवानुवाच चतुर्विधा भजन्ते मां जनाः सुकृतिनोऽर्जुन आर्तो जिज्ञासुरर्थार्थी ज्ञानी च भरतर्षभ। तेजः क्षमा धृतिः शौचम् अद्रोहो नातिमानिता भवन्ति सम्पदं दैवीम् अभिजातस्य भारत। दम्भो दर्पोऽभिमानश्च क्रोधः पारुष्यमेव च अज्ञानं चाभिजातस्य पार्थसम्पदमासुरीं। दैवी सम्पद्विमोक्षाय निबन्धायासुरीमता आशु च सम्पदं दैवीम् अभिजातोऽसि पाण्डव। नान्तोऽस्ति मम दिव्यानां विभूतीनां परन्तप। एष तुद्देशतः प्रोक्तः विभूतेर्विस्तरो मया। यद्यद्विभूतिमत्सत्त्वं श्रीमदूर्जितमेव वा तत्तदेवावगच्छत्वं मम तेजोंशसम्भवम्। मय्येव मन आधत्स्व मयि बुद्धिं निवेशय निवसिष्यसि मय्येव अत ऊर्ध्वं न संशयः। अर्जुन उवाच एवमेतद्यथार्थत्वम् आत्मानं परमेश्वर द्रष्टुमिच्छामि ते रूपम् ऐश्वरं पुरुषोत्तम। श्रीभगवानुवाच न तु मां शक्यसे द्रष्टुम् अनेनैव स्वचक्षुषा दिव्यं ददामि ते चक्षुः पश्य मे योगमैश्वरम्। सञ्जय उवाच एवमुक्त्वा ततो राजन् महायोगेश्वरो हरिः दर्शयामास पार्थाय परमं रूपमैश्वरम्। अर्जुन उवाच किरीटिनं गदिनं चक्रिणं च तेजो राशिं सर्वतो दीप्तिमन्तं पश्यामि त्वां दुर्निरीक्ष्यं समन्तात् दीप्तानलार्कद्युतिमप्रमेयम्। अदृष्टपूर्वं हृषितोऽस्मि दृष्ट्वा भयेन च प्रव्यथितं मनो मे। तदेव मे दर्शय देवरूपं प्रसीद देवेश जगन्निवास। श्रीभगवानुवाच सुदुर्दर्शम् इदं रूपं दृष्टवानसि यन्मम। देवा अप्यस्य रूपस्य नित्यं दर्शनकाङ्क्षिणः। ब्रह्मभूतः प्रसन्नात्मा न शोचति न काङ्क्षति समः सर्वेषु भूतेषु मद्भक्तिं लभते पराम्। सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वा सर्वपापेभ्यः मोक्षयिष्यामि मा शुचः।
अन्तकाले च मामेव स्मरन् मुक्त्वा कलेवरं यः प्रयाति समद्भावं याति नास्तत्र संशयः आब्रह्मभुवनान् लोकाः पुनरावर्तिनोऽर्जुन मामुपेत्य तु कौन्तेय पुनर्जन्म न विद्यते तेषामहं समुद्धर्ता मृत्युसंसारसागरात् भवामि न चिरात् पार्थ मय्यावेशितचेतसाम् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे भक्तियोगश्लोकसङ्ग्रहः हरिः ॐ तत्सत् श्रीकृष्णार्पणमस्तु। Namaste all. For decades, plastic pollution has been seeped into every corner of the world, leaching into the water we drink, into the food we eat, and our bodies too. So as we prepare to celebrate World Environment Day 2025 on June 5th with theme Ending Plastic Pollution Globally, to mark this important occasion, we, the Student Council, SVSL School of Yoga and Naturopathic Medicine, is organizing a series of exciting Environment Day competitions aimed at raising the awareness and encouraging the action through creativity. So we have various competitions organized. Next. Eco Collage, Bottle the Beauty, which is nothing but bottle painting, Trash to Treasure, the best out of waste, Pixel for the Planet, it's a digital poster contest, and Reel It Green, which is a reel competition aimed at the theme Youth and Environment Responsibility. So all the students are encouraged to participate and showcase their talent and their concern for the environment in creative ways. Details about the rules and registrations will be shared soon in all the groups. And let us join hands to make this Environment Day a meaningful and inspiring event. And remind ourselves that the earth doesn't need us, we need the earth. So expecting active participation from all these schools of yoga, Shushruta Ayurvedic Medical College and Shushruta College of Nursing. Thank you all. सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः।